वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायणाधोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातन रमानाथो महीभर्ता भूतरः पुरुषोत्तम चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशन श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवास श्रीनिवास श्रियःपतिः अच्युतानन्त गोविन्दो विष्णुवेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तितं यस्य विष्णोरमिततेजसा त्रिकाले यः पठेत् नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बन्धो मुच्येत् बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम् विष्णो लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरि माहात्म्ये श्रीवेङ्कटेश अष्टकं सम्पूर्णम्। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायणाधोक्षजः श्रीधरः पुण्डरीकाक्ष
सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातन रमानाथो महीभर्ता भूतरपुरुषोत्तम चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशन श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुवेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तितं यस्य विष्णोरमिततेजसा त्रिकाले यः पठेत् नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बन्धो मुच्येत् बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरि माहात्म्ये श्रीवेङ्कटेश अष्टकं सम्पूर्णम्। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायणाधोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातन रमानाथो महीभर्ता भूतरः पुरुषोत्तम चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशन श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवास श्रीनिवास श्रियपतिः
अच्युतानन्त गोविन्दो विष्णुवेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तितं यस्य विष्णोरमिततेजसा त्रिकाले यः पठेत् नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बन्धो मुच्येत् बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनम् सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरि माहात्म्ये श्रीवेङ्कटेश अष्टकं सम्पूर्णम्।